नमस्कारः स्वागतमत्र भवतां सर्वेषां अस्मिन् संस्कृतवार्ता प्रसारणे अहमस्मि प्रणवदेव आर्यः सम्प्रति अद्यतनवार्ताः विश्वचषक फुटबॉल स्पर्धा मालिकायाः विंशं संस्करणं ब्राजील देशे साओ पावलो नगरे सोल्लासं समारब्धम् एरेना कोरियन्थियन्स स्थले समायोजिते भव्ये शुभारंभ समारंभे प्रथितयश कलाकारैः स्वीयकलाः प्रदर्शिताः प्रारंभिक स्पर्धा स्तरः श्रृंखलात्मक स्पर्धा रूपो भविष्यति। प्रत्येकं च वर्गस्य अग्रणी स्पर्धक दलद्वयं निर्णायक स्पर्धा वर्गे प्रवेक्ष्यते। वर्तमान वर्षीयं विश्वचषक फुटबॉल स्पर्धा महोत्सवं अभिलक्ष्य प्रधानमंत्रिणा नरेन्द्र मोदिना गतदिने प्रवेशपत्र मुद्राङ्कः एकः प्रकाशितः। अवसरेस्मिन् भाषमाणः प्रधानमंत्री प्रावोचत् यत् क्रीडाः किल विश्वस्य राष्ट्राणां मध्ये ऐक्यात्मभावयोः आधानकर्यः सिद्ध्यन्ति। बालेषु क्रीडाभिरुचिम् अभिवर्धयितुं नरेन्द्र मोदिना समाकारितम्। क्रीडाः खलु बालानां सर्वांगीण विकास साधिन्यः सन्ति। छत्तीसगढ़ राज्ये दुर्ग जनपदे अवस्थिते भिलाई लौहसार संयंत्रे गतदिने तथोक्त रूपेण विषाक्तवाति प्रसरणम् अनुसृत्य उपमहाव्यवस्थापक द्वय समेताः षड् जनाः निहताः, कतिपय अन्ये च आहताः। संयंत्र द्वारा प्रसारिते विज्ञप्त्यां भणितं यत् जीसीपी अग्निभाण्डे विस्फोटानन्तरं गतसायं सार्धषड्वादने वातिक्षरणमिदं संवृत्तं, तत्परिसरस्थाः लोकाः च दुष्प्रभाविताः। दुर्घटनायाः कारणानि अन्वेक्षितुम् उच्चस्तरीय अन्वेक्षणम् आदिष्टम्। वाते दुष्पीडितानां साहाय्यार्थं व्यवस्थापनेन पूर्णतः प्रयतिष्यते। मुख्यमन्त्रिणा रमण सिंहेन दुर्घटनाम् एनाम् आलक्ष्य विषादः प्रकाशितः। तेन विज्ञापितं यत् दुष्प्रभावितलोकेभ्यः उत्तमोत्तम चिकित्सासौविध्यम् आपादयिष्यते। दुष्प्रभावितलोकाः भिलाई रुग्णालये उपचार्यन्ते। उत्तर प्रदेशे वदायुस्थलीयम् अपराधकाण्डम् अन्वेक्षितुं न्यायवैद्यक विशेषज्ञयुतं विंशति सदस्यात्मकं केन्द्रीयान्वेक्षण विभागीयं वृन्दमेकम् अद्य तत्र समायाति। अमुना वृन्देन घटनाचित्रम् अभिकल्प्य तद् अन्वीक्षिष्यते। उपमहानिरीक्षकस्तरीयः अधिकारी अस्य वृन्दस्य अध्यक्षपदे वर्तते। बदायुनगरे अल्पवयीन भगिनीद्वयस्य सामूहिकबलात्कारानन्तरं हत्याघटना सन्दर्भे केन्द्रीयान्वेक्षण विभागेन गतदिने पञ्चजनान् विरुध्य प्रकरणमेकं पञ्जीकृतम्। अपराधिनो विरुध्य प्रभाविशास्त्रे आसफल्यार्थम् अधिक्षिप्तात् उत्तरप्रदेश आरक्षिबलात् अमुना विभागेन अन्वीक्षणकार्यम् एतत् अधिगृहीतम्। नर्मदा नियन्त्रण प्राधिकरणेन सरदार सरोवर इत्याख्य जलावष्टम्भस्य प्रोन्नयन विषयकं निर्णयम् आलक्ष्य गुजरात मुख्यमंत्रिणा आनंदीबेन पटेलेन ह्यः प्रधानमंत्रिणे नरेन्द्र मोदिने धन्यवादः प्रकाशितः। जलावष्टम्भस्य प्रोन्नयनेन गुजरातस्य प्रायः 18 लक्ष हेक्टेयर मिता, राजस्थानस्य च प्रायः 2.5 लक्ष हेक्टेयर मिता कृषिभूमिः सिंचिता भविष्यति। 35 अधिक नगराणि गुजरातस्य प्रायः 8,500 ग्रामाः, राजस्थानस्य च प्रायः 1,100 ग्रामाः पेयं जलं प्राप्स्यन्ति। इराक देशे गतदिने चिरात् सुरक्षाबलेषु प्रतिनिवृत्तेषु सत्सु उग्रवादिभिः बगदाद नगरस्य ईशान्यदिग्विभागे दियाला प्रान्तस्य महत्त्वाधायी नगरद्वयम् अधिगृहीतम्। साम्प्रतं च तेषाम् आक्रमणं राजधानीं बकुवा नगरीं प्रति अग्रेसरति। इराकस्य उत्तरीय भागानां नियन्त्रणानन्तरं विगतदिने उग्रवादिनाम् आक्रमणे तैः जलावला सादिया क्षेत्रयोः स्वीयाधिकारः प्रतिस्थापितः। अत्रांतरे संयुक्त राष्ट्र सुरक्षा परिषदा इराके तत्कालं सर्वसमावेशक मन्त्रणायै समाकारितम्। अनया च उग्रवादिनां कृत्यजातं विगर्हितम्। 15 सदस्यात्मिका इयं संस्था आतंकवाद विरोधे प्रवर्तमान संघर्षे इराकीय प्रजाः प्रशासनं च प्रति पूर्ण समर्थनं प्रत्यपादयत्। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनः समागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।